ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं व्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजाप्राणः श्रुतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं व्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजाप्राणः श्रुतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं व्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्
सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतु कर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं व्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतु कर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं व्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतु कर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं व्यागणो रणम् उपगम्य ब्रवीद्रामम्
अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं, येन सर्वानरेण वत्स समरे विजयिष्यति। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं, जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं, चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं, पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः, एष देवासुरगणान् लोकान् पाति गवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः, महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः। पितरो वसवः साध्या याश्विनो मारुतो मनुः, वायुर्विहिन् प्रजा प्राणः श्रुतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान्, सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं, रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। देवतैश्च समागम्य द्रष्टुं व्यागणो रणम्, उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं, येन सर्वानरेण वत्स समरे विजयिष्यति। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं, जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं, चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं, पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः, एष देवासुरगणान् लोकान् पाति गवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः, महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः। पितरो वसवः साध्या याश्विनो मारुतो मनुः, वायुर्विहिन् प्रजा प्राणः श्रुतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान्, सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं, रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। देवतैश्च समागम्य द्रष्टुं व्यागणो रणम्, उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं, येन सर्वानरेण वत्स समरे विजयिष्यति। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं, जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं, चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं, पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः, एष देवासुरगणान् लोकान् पाति गवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः, महेन्द्रो धनदः कालो यमः सोमो
यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतो कर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतो कर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतो कर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं
अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजाप्राणः श्रुतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजाप्राणः श्रुतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजाप्राणः श्रुतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान्
सुवर्णशुदर्शो भानु हिरण्यरेतादिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। देवतश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः। पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजाप्राणः श्रुतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेतादिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। देवतश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः। पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजाप्राणः श्रुतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेतादिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। देवतश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं
भास्करं भुवनेश्वरम् सर्वदेवात्मक योष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतु कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मक योष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतु कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मक योष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतु कर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतश्च समागम्य द्रष्टुं भ्यागणो रणम्
उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वा नरेण वत्स समरे विजयिष्यति। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः। पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजाप्राणः श्रुतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। देवतश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वा नरेण वत्स समरे विजयिष्यति। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः। पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजाप्राणः श्रुतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। देवतश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वा नरेण वत्स समरे विजयिष्यति। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः
महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं भ्यागणो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यति आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्धतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकयोष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाङ्पतेः पितरो वसवः साध्या याश्विनो मारुतो मनुः वायुर्विहिन् प्रजा प्राणः श्रुतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गवस्तिमान् सुवर्णशुदर्शो भानु हिरण्यरेता दिवाकरः।